वासुदेवाय। तृतीयः स्कन्धः। अथ चतुर्थोऽध्यायः। उद्धव उवाच अथ ते तदनुज्ञाता भुक्त्वा पीत्वा च वारुणीं तया बिभ्रंसितज्ञाना दुरुक्तैर्मम पस्पृशुः तेषां मैरेयदोषेण विषमीकृतचेतसाम् निम्लोचतिरवावासीत् वेणूनामिव मर्दनम्। भगवान् स्वात्ममायाया गतिं तामवलोक्य सः सरस्वतीमुपस्पृश्य वृक्षमूलमुपाविशत्। अहं चोक्तो भगवता प्रपन्नार्तिहरेणः बदरीं त्वं प्रयाहीति स्वकुलं सञ्जिहीर्षुणा। अथापि तदभिप्रेतं जानन्नहमरिन्दम पृष्ठतोऽन्वगमं भर्तुः पादविश्लेषणाक्षमः। अद्राक्षमेकमासीनं विचिन्वन् दयितं पतिं श्रीनिकेतं सरस्वत्यां कृतकेतमकेतनम्। श्यामावदातं विरजं प्रशान्तारुणलोचनम् दोर्भिश्चतुर्भिर्विदितं पीतकौशाम्बरेण च वामऊरावधिसृत्य दक्षिणाङ्घ्रिसरोरुहम्। अपाश्रितार्भकाश्वत्थ मकृशं त्यक्तपिप्पलम्। तस्मिन् महाभागवतो द्वैपायनसुहृत्सखा लोकाननुचरन् सिद्ध आससादयदृच्छया। तस्यानुरक्तस्य मुनेर्मुकुन्दः प्रमोदभावानतकन्धरस्य आशृण्वतो मामनुरागहास समीक्षया विस्रमयन्नुवाच। श्रीभगवानुवाच वेदाहमन्तर्मनसीप्सितं ते ददामि यत्तत् दुरवापमन्यैः। सत्रे पुरा विश्वसिजां वसूनां मत्सिद्धिकामेन वसो त्वयेष्टः। स एष साधो चरमो भवाना मासादितस्ते मदनुग्रहो यत्। यन्मां नृलोकान् रहओसृजन्तं दिष्ट्या ददृशवान् विशदानुवृत्त्या। पुरा मया प्रोक्तमजायनाभ्ये पद्मे निषण्णाय ममादिसर्गे।
ज्ञानं परं मन्महिमावभासं यत्सूरयो भागवतं वदन्ति इत्यादृतोक्तः परमास्य पुंसः प्रतीक्षणानुग्रहभाजनोऽहम् स्नेहोत्थरो मा स्खलिताक्षरस्तं मुञ्चन् शुचः प्राञ्जलिराबभासे कोन्वीसते पादसरोजभाजां सुदुर्लभोऽर्थेषु चतुर्ष्वपीह तथापि नाहं प्रवृणोमि भूमन् भवत्पदाम्भोजनिसेवनोत्सुकः कर्माण्यनिहस्य भवो भवस्य ते दुर्गाश्रयोऽथारिभयात् पलायनम् कालात्मनो यत् प्रमदायुताश्रयः स्वात्मन् रते खेद्यति धीर्विदामिह मन्त्रेषु मां वा उपहूय यत्त्वमकुण्ठिताखण्डसदात्मबोधः पृच्छेः प्रभो मुग्ध इवाप्रमत्तस्तन्नो मनो मोहयतीव देव ज्ञानं परं स्वात्मरहः प्रकाशं प्रोवाच कस्मै भगवान् समग्रम् अपेक्षमं नो ग्रहणाय भर्तर्वदाञ्जसा यत् वृजिनं तरेम इत्यावेदितहार्दाय मह्यं स भगवान् परः आदिदेशारविन्दाक्ष आत्मनः परमां स्थितिम् स एव माराधितपादतीर्था दधीत तत्त्वात्मविबोधमार्गः प्रणम्य पादौ परिवृत्य देव मिहागतोऽहं विरहातुरात्मा सोऽहं तद्दर्शनाह्लाद वियोगार्तियुतः प्रभो गमिष्ये दयितं तस्य बदर्याश्रममण्डलम् यत्र नारायणो देवो नरश्च भगवान् ऋषिः मृदुतीव्रं तपोदीर्घं ते पाते लोकभावनौ श्रीशुक उवाच इत्युद्धवादुपाकर्ण्य सुहृदां दुःसहं वधं ज्ञानेनाशमयत्क्षत्ता शोकमुत्पतितं बुधः सतं महाभागवतं व्रजन्तं कौरवर्षभः विस्रम्भादभ्यधत्तेदं
मुख्यं कृष्ण परिग्रहे। विदुर उवाच ज्ञानं परं स्वात्मरहः प्रकाशम् यदाह योगेश्वर ईश्वरस्ते वक्तुं भवान्नोर्हति यद्धि विष्णोर्भृत्याः स्वभृत्यार्थकृतश्चरन्ति। उद्धव उवाच ननु तेस्तत्त्वसंराध्य ऋषिः कौसारवोऽन्तिमे साक्षाद् भगवता दिष्टो मर्त्यलोकं जिहासता। श्रीशुक उवाच इति सह विदुरेण विश्वमूर्तेर्गुणकथया सुधया प्लावितोरुतापः क्षणमिव पुलिनेयमश्वशुस्तां समुचित औपगर्विनिशां ततोगात्। राजोवाच निधनमुपगतेषु वृष्णिभोजेष्वधिरथयूथपयूथपेषु मुख्यः स तु कथमवशिष्ट उद्धवो यत् धरिरपि तत्यज आकृतिं त्र्यधीशः। श्रीशुक उवाच ब्रह्मशापापदेशेन कालेनामोघवाञ्छितः संहृत्य स्वकुलं नूनं त्यक्ष्यन् देहमचिन्तयत् अस्मान् लोकादुपरते मयि ज्ञानं मदाश्रयम् अर्हत्युद्धव एवाद्धा सम्प्रत्यात्मवतां वरः। नोद्धवोऽन्वपि मन्यूनो यद्गुणैर्नार्दितः प्रभुः अतो मद्वयुनं लोकं ग्राहयन्निह तिष्ठतु। एवं त्रिलोकगुरुणा सन्दिष्टः शब्दयोनिना बदर्याश्रममासाद्य हरिमीजे समाधिना। विदुरोऽप्युद्धवात् श्रुत्वा कृष्णस्य परमात्मनः क्रीडयोपात्तदेहस्य कर्माणि श्लाघितानि च देहन्यासं च तस्यैवं धीराणां धैर्यवर्धनम् अन्येषां दुष्करतरं पशूनां विकलवात्मनाम् आत्मानं च कुरु श्रेष्ठ कृष्णेन मनसेक्षितम्। ध्यायन् गते भागवते रुरोद प्रेम विह्वलः कालिन्द्याः कतिभिः सिद्ध अहोभिर्भरतर्षभः। प्रापद्यत स्वः सरितं यत्र मित्रासुतो मुनिः। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धव संवादे चतुर्थोऽध्यायः। श्रीकृष्णार्पणमस्तु।